व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फुटिगृज्रे पुण्डरीके निषण्णः अम्लानश्रीरमृतविषैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य नाज्झलो इति सूत्रस्य व्याख्यानं प्रचलति। तत्र नाज्झलो इति सूत्र व्याख्यान प्रसंगे ह्यस्तने तत्र विचारः सञ्जातः यत् यः शकारः वर्तते सः शकारे तत्र अच्त्वमपि वर्तते हल्त्वमपि वर्तते। अतः अनयोः नाज्झलो इति सूत्रेण सवर्णसंज्ञा निषेधात् सवर्णसंज्ञा न स्यात्। तेन परश्शतानि इत्यत्र शकारस्य झरोझरि सवर्णे इति सूत्रेण लोपः न भविष्यति। यतो हि अत्र परश्शतानि इत्यत्र शतात् पराणि इति विग्रहे अत्र कर्तृकरणे कृता बहुलम् इति इत्यनेन समासः भवति। बाहुलतात् उद्योतकारः अत्र मयूरवंशकत्वादपि समासं मन्यते अथवा सुसुपा इति वा समासः इत्यूरूपेण नागेशभट्टः स्वीकरोति। अत्र अनच च इति सूत्रेण द्वित्वे सति परश्शतानि इत्यत्र शकारत्रयस्य स्थितिः भवति। शतानि घटकः शकारः एकः, परश्शतानि इत्यत्र यः शकारः तस्य अनच च इति सूत्रेण द्वित्वे सति शकारत्रयस्य स्थितिर्भवति। तत्र प्रथमः शकारः हल्त्वेन गृह्यते, द्वितीयः झर्त्वेन, तृतीयः अपि झर्त्वेन। तत्फलतः झरोझरि सवर्णे इति सूत्रेण तत्र एकस्य लोपे सति अत्र परश्शतानि इति रूपं सिद्ध्यति। अत्र झरोझरि इति सवर्णे इति सूत्रस्य प्रवृत्तिरेव न स्यात्। अतः एतस्य समाधानं कथं स्यात् इति प्रश्नः। एतस्य समाधानं भाष्यकारः करोति, तत्र वार्तिककारः करोति। किं भाष्यकारः सुवार्तिकं व्याख्यात्येव। तत्र वार्तिककारः कथयति सिद्धम् अनच्त्वात्, अर्थात् शकारः तत्र अच्त्वं तत्र अस्त्येव नहि, हल्त्वमेव वर्तते। अतः तत्र सवर्णसंज्ञायाः तत्र निषेधः न भवितुमर्हति। हलोः तत्र सवर्णसंज्ञा परस्परं भवत्येव। येषां हलां तत्र तुल्यस्य प्रयत्नत्वं वर्तते। एवं रूपेण समाधानं वर्तते। किन्तु अत्र विचारः भवति, अत्र भाष्यकारः कथयति सिद्धमेतत्, अर्थात् अनस्त्वात् सिद्धमेतत्। कथम् अनस्त्वात्, कथम् अनच्त्वम्? एतस्मिन् विषये भाष्यकारः अनच्त्व विषये पूर्वं तत्र समाददाति यत् स्पृष्टं स्पर्शानां करणं, स्पर्शानां तत्र स्पृष्टप्रयत्नः भवति। ईषत् स्पृष्टम् अन्तस्थानम्, अन्तस्थवर्णानां यवरल एतेषां तत्र ईषत् स्पृष्टः अभ्यन्तरप्रयत्नः भवति। विवृतां स्वराणां च तत्र ऊष्मणां स्वराणां च तत्र विवृतिप्रयत्नः। अत्र भाष्यकारः कथयति विवृतं स्वराणाम् इत्येव उचितं वर्तते। अत्रैव ईषत् स्पृष्टमन्तस्थानाम् इत्यस्मात् ईषत् इत्यस्य अनुवृत्तिर्विधीयते। तेन ईषद् विवृतम् ऊष्मणां विवृतं स्वराणाम् एवं रूपेण तत्र विचारः भवति। तत्र केवलं पूर्वं विवृत इत्यत्र ईषत् इत्यस्य अनुवर्तने सति ईषद् विवृतम् ऊष्मणाम् इति तत्र भवति। पुनः ईषत् इत्यस्य निवृत्तिर्जायते, स्वराणां केवलं विवृतप्रयत्नः एव भवति। एवं रीत्या अत्र आभ्यन्तरप्रयत्नभेदात् अनयोः तत्र
सवर्ण संज्ञा न भवति। अस्मात् हेतोः अत्र शकारे अनच्त्वं सिद्ध्यत्येव। अत्र प्रायः सर्वे व्याख्याकाराः ये सन्ति ते सर्वे नाझलो इति सूत्रस्य अनेन विवेचनेन प्रत्याख्यानं स्वीकुर्वन्ति। अत्र कैयटः कथयति सूत्र प्रत्याख्यान साधारण मुक्तम प्रयत्न भेदात् अझलो सवर्ण संज्ञाः प्राप्तिरेव नास्ति। एवं रूपेण तस्य प्रत्याख्यानं स्वीकरोति प्रदीपकारः। नागेश भट्टः अपि कथयति ऐङ्गवचोः परस्पर सावरण्या भावाय विरुतत्व व्याख्यानानाम विसरण संज्ञा नियामकत्वस्य सूत्रमतेपि आवश्यकत्वेन तदाश्रित्य सूत्रानारंभ एव ज्यायान् किंच दीर्घप्लुत हकारयोः सावर्ण व्यावृत्ते इदमपि तस्य आवश्यकम्। एवं रूपेण सूत्र प्रत्याख्यानं विदधाति। अत्र प्रश्नः भवति किम् एतद् यद् व्याख्यानं वर्तते तत्र वार्तिककारस्य यत् सिद्धम् अनस्त्वात् एतस्य व्याख्यानं यत् अनस्त्वं कथं सिद्ध्यति एतद्विषये भाष्यकारस्य यद् व्याख्यानं वर्तते तत् किं सिद्धान्त भाष्यं भवितुमर्हति न वा इति तावत् विचार्यते। पूर्वम् अत्र ईषत् इत्यनुवर्तते विवृतम् ऊष्मणाम् इति भाष्यकारस्य कथनमस्ति। अत्र विचारः भवति यत् कथम् एतस्य अत्र ईषत् विवृतम् ऊष्मणाम् इति प्रयत्नः भवितुमर्हति न वा। यतो हि अनेन भाष्य व्याख्यानेन ईषद् विवृत्त प्रयत्नः ऊष्मणां भवति। पाणिनिः तु शिक्षायां कथयति ऊष्मणां स्वराणां च विवृतं करणमुच्यते एवं रूपेण तत्र समाहितं वर्तते। पाणिनिमते तत्र एतेषाम् ऊष्मणां तत्र विवृत प्रयत्नः एव वर्तते। किन्तु अत्र भाष्यकारः अनस्त्व विषये इत्थं व्याख्यातवान् किमत्र उचितमस्ति एतस्मिन् विषये या अस्माकं प्रयत्न विषये परंपरा वर्तते तां परंपराम् अत्र वयं विचारयामः। यत्र का परंपरा वर्तते तत्र ऋक् प्रातिशाख्ये स्वरोनुस्वारोष्मणाम् अस्पृष्टं स्थितम् एवं रूपेण तत्र अस्पृष्टं प्रयत्नम् अत्र वर्तते। अस्पृष्टं नात् स्पृष्ट भिन्नं तस्य व्याख्यानं यद् वर्तते तत्र स्वरानुस्वारोष्मणाम् अस्पृष्टं नाम विवृतं प्रयत्नं तत्र व्याख्यातं व्याख्याकारेण। नैके कंठ्यस्य स्थितम् आहुः ऊष्मणम् इत्यपि तथैव व्याख्यातम्। शुक्ल यजुर्वेद प्रातिशाख्ये प्रयत्न विषये तत्र किमपि चिन्तनं नास्ति। ऋक् तन्त्रे तत्र उक्तमस्ति स्वराणाम् ऊष्मणां च विवृत प्रयत्नः विवृत्तरम् आकारैकारोकाराणाम् एवं रूपेण तत्र कथितमस्ति। शौनक चतुरध्याय्याम् ऊष्मणां विवृतं स्वराणां च एते अस्पृष्टम् एवं रूपेण तत्र व्याख्यातम्। एकारौकारयोः विवृत्तरम् ऐकारौकारयोः विवृत्तमं ततोपि आकारः संवृतः अकारः एवं रूपेण व्याख्यानमस्ति। अग्निपुराणेऽपि यत्र एतेषाम् आभ्यन्तर प्रयत्नानां विवेचनं वर्तते तत्र लिखितमस्ति अचो स्पृष्टा यणस्त्वीष नेमिस्पृष्टः शलाः स्मृताः। तो नेमिस्पृष्टा तत्र ईषति स्पृष्टाः शलाः स्मृताः एवं रूपेण नहीं अचो स्पृष्टाः यणस्त्वीषन् अर्थात तत्र यणः इतस्पृष्टाः नेमिस्पृष्टाः अर्धस्पृष्टाः अर्थात विवृताः प्रयत्नशालाः शेषाः स्पृष्टाः हलाः प्रोक्ता निबोधानुप्रदानता एवं रूपेण व्याख्यातम्। याज्ञवल्क्य शिक्षायामपि तथैव उक्तमस्ति ईषत् पृष्ठाः तु अन्तस्थाः ऊष्माणा अर्धस्पृशाः स्वराः।
तो एवं रूपेण तत्र वर्णानां विषये अत्र लिखितं वर्तते। अर्धस्पृशा इत्यस्यापि विवृत प्रयत्नः एवं रूपेण तस्य व्याख्यानं व्याख्याकारः कुर्वन्ति। पाणिनिशिक्षा विषये अस्माभिः उक्तमेव स्वराणाम् ऊष्मणां चैव विवृतं करणं स्मृतं तत्र लिखितम् अस्ति। माण्डूकशिक्षायामपि लिखितमस्ति यमानां संवृतं प्राहुर्विवृतं च स्वरोष्मणाम् एवं रूपेण तथा व्याख्यातं वर्तते। शैशरीय शिक्षा या वर्तते तत्र लिखितमस्ति स्वराणाम् ऊष्मणां चैव विवृतं करणं स्मृतं। भरतनाट्यशास्त्रे यत्र वर्णानां विवेचनं वर्तते तत्रापि लिखितं वर्तते स्पृष्टा काद्या मान्ता सशशा हकारास्तथा विवृतः अन्तस्था संवृतः गौणनयमा नासिकोद्भवा एवं रूपेण तत्र व्याख्यातं वर्तते। आपिशलि शिक्षा विषये लिखितमस्ति आभ्यन्तरस्तावत् स्पृष्टकरणाः स्पर्शाः ईषत् स्पृष्टकरणाः अन्तस्थाः ईषद् विवृतकरणाः ऊष्माणाः विवृतकरणाः स्वराः तेभ्य ये ओ विवृतरौ ताभ्याम् ऐ औ ताभ्याम् आकारः संवृतो अकारः। एवं रूपेण आपिशलि शिक्षायाम् ऊष्मणाम् ईषद् विवृतं तत्र आभ्यन्तर प्रयत्नः कथितः वर्तते। चान्द्रवर्ण सूत्राणि यानि सन्ति तत्रापि लिखितं अस्ति तत्र आभ्यन्तरः संवृतत्वं विवृतत्वं स्पृष्टत्वं ईषत् स्पृष्टत्वं संवृतत्वं अकारस्य विवृतत्वं स्वराणाम् ऊष्मणां तेभ्यो विवृतत्वं एदोतौः ताभ्याम् ऐदौतोः ताभ्यामपि आकारस्य स्पृष्टत्वं स्पर्शानाम् ईषत् स्पृष्टम् अन्तस्थानम्। तो एवं एतेषु सर्वेषु ग्रन्थेषु केवलं तत्र आपिशल शिक्षां विहाय सर्वे ये तत्र शिक्षाकाराः अथ च ये सन्ति तत्र प्रातिशाख्यकाराः ते सर्वेपि केवलं शाकलं विहाय सर्वे तत्र विवृत प्रयत्नमेव एतस्य स्वीकुर्वन्ति। अत्र किम् उचितं वर्तते इति तावत् विलोकनीयं वर्तते। भाष्यकारस्य च किं तात्पर्यम् आगच्छति। यदि भाष्यकारः यथा तत्र व्याख्याति तया रीत्या तु एतस्य स्वरूपं तथैव सिद्ध्येत् अर्थात् नाधिरो इति सूत्रं प्रत्याख्यातं भवति। किन्तु भाष्यकारः यदा तत्र अनन्तरं व्याख्याति तत्र लिखितम् अस्ति सिद्धम् अनस्त्वात् सिद्धमेतत् कथम् अनस्त्वात् कथम् अनस्त्वं वाक्यापरिसमाप्तेर्वा इत्येवं रूपेण अन्ते व्याख्याति। न तु तत्र ईषत् स्पृष्टम् ईषद् विवृतम् ऊष्मणाम् इत्यादि रीत्या तत्र व्याख्याति। अनया रीत्या ज्ञायते यत् तत्र ईषत् विवृतम् ऊष्मणां यत् कथनं विवृतं स्वराणाम् ईषत् इति वर्तते इत्यादि यद् व्याख्यातं वर्तते तत् केवलं सिद्धम् अनस्त्वात् इति वार्तिक ग्रंथ व्याख्यानाय वर्तते। कथं तत्र सिद्ध्यते। अतएव भाष्यकारः तत्र सिद्धान्ततया अत्र अनस्त्व विषये अपरं हेतुं तत्र प्रदर्शयति। किंच तत् कश्च स हेतुः वाक्यापरिसमाप्तेर्वा इति। वाक्यापरिसमाप्तेर्वा पुनः सिद्धमेतत् अर्थात अनस्त्वं यत् सिद्ध्यति तत्र वाक्यापरिसमाप्ति इति न्यायेन सिद्ध्यति। किमिदं वाक्यापरिसमाप्तेः अर्थात वाक्यापरिसमाप्ति न्यायः कः अत्रोच्यते। वर्णानाम् उपदेशस्तावत् उपदेशोत्तरकाला इति संज्ञा कालः आदिरन्तेन सहित इति प्रत्याहारः प्रत्याहारोत्तरकाला सवर्ण संज्ञा सवर्ण संज्ञोत्तरम् अणुदि सवर्णस्य च प्रत्ययः इति सवर्ण ग्रहणम् एतेन सर्वेण समुदितेन वाक्येन अन्यत्र सवर्णानां ग्रहणं भवति न स्वस्मिन् नापि स्वाङ्गे इति तत्र योज्यते एवं रूपेण वाक्यापरिसमाप्ति इत्यस्य तात्पर्यम्। अत्र एतस्य मुख्यं तात्पर्यं किम् आगच्छति। वर्णानाम् उद्देशः तत्र अयुण् ऋलृक् एवं रूपेण तत्र कृतं वर्तते कृतः वर्तते उपदेशः। उपदेशस्य प्रयोजनं तत्र तथैव लिखितं वर्तते। तत्र
इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि एव रूपेण तत्र तेषां अणु अयुण् इत्यादि सूत्राणां प्रयोजनं तत्र दत्तं वर्तते। अतएव अत्र लिखितमस्ति उपदेशोत्तरकाल इति संज्ञा पूर्वं अर्थात् इति संज्ञा हलन्त्यमिति सूत्रेण भवति। इति संज्ञोत्तरकालः आदिरन्तेन सहेतः इति प्रत्याहार सिद्धिः भवति। प्रत्याहारोत्तरकालः सवर्ण संज्ञा जाति यदा प्रत्याहार सिद्धि स्यात् तदा यतो हि प्रत्याहार सिद्धि विषये तत्र आदिरन्तेन सहित सूत्रस्य आवश्यकता कथं भवति इति विषये पश्चात् तत्र विचारं विधास्यामि। अनन्तरं सवर्ण संज्ञोत्तरकालम् अणुदि सवर्णस्य प्रति सूत्रस्य सवर्ण ग्रहणं तात्पर्यम् इत्थमस्ति यदा अणुदि सवर्णश्चा प्रत्ययः इति सूत्रस्य वयं तत्र वाक्य तत्र शाब्दबोधं कुर्मः वाक्यार्थबोधं कुर्मः तत्र वाक्यार्थज्ञाने पदार्थज्ञानं कारणम् इति नियमः वर्तते। तत्र अणि इत्यस्य ज्ञानं कथं स्यात् सवर्ण इति पदस्य ज्ञानं कथं स्यात् सवर्णपदज्ञानाय तत्र तत्र तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रम् उपस्थितं भवति। किन्तु अत्रापि एतस्य ज्ञानं पूर्वं स्यात् तत्र नाझ्झलो इति सूत्रम् आगच्छति। तत्सूत्रं कथयति यत् अझ्झलो सवर्णसंज्ञा न भवति। तर्हि अच् पदार्थः कः हल पदार्थः कः एतस्य ज्ञानम् अपेक्षितं वर्तते। तस्य ज्ञानं कथं स्यात् तर्हि अत्र तस्य परिज्ञानाय उपस्थितं भवति आदिरन्तेन सहिता इति सूत्रम्। तत्रापि इत् पदार्थः वर्तते। इत् पदार्थस्य ज्ञानं कथं स्यात् इत् पदार्थज्ञानाय अत्र उपस्थितं भवति हलन्त्यम् इति सूत्रम्। हलन्त्यम् इति सूत्रे उपदेशपदार्थः वर्तते। उपदेशस्य ज्ञानं कथं स्यात् तदर्थम् उपस्थितं भवति अयुण् इत्यादि सूत्राणि उपस्थितानि भवन्ति। अतएव अत्र पूर्वं तत्र वर्णानाम् उपदेशार्थात् अयुण् इत्यादि सूत्राणाम् उपदेशस्य ज्ञानं भवति। तदा हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधः भवति। अनन्तरं तत्र इति संज्ञायाः ज्ञानं भवति। इति संज्ञायाः ज्ञानानन्तरम् आदिरन्तेन सहिता इति सूत्रेण तत्र अच् प्रत्याहारस्य हल प्रत्याहारस्य ज्ञानं जायते। तदनन्तरं तत्र नाझ्झलो इति सूत्रस्य वाक्यार्थबोधः भवति। यत् ययोः अझ्झलोः तत्र आभ्यन्तर प्रयत्नस्य अथ च तत्र ताल्वादि स्थानस्य तुल्यता वर्तते तयोः अझ्झलोः सवर्णसंज्ञाः निषेधः भवति। तेन अकार हकारयोः इकार शकारयोः ऋकार षकारयोः नृकार सकारयोः तत्र या सवर्णसंज्ञा प्राप्ता भवति तत्र तुल्यास्य प्रयत्नं सवर्ण सूत्रेण तस्याः सवर्णसंज्ञाः अत्र निषेधः भवति। एवं रूपेण तत्र आगतम्। अनन्तरं तत्र अणुदिसवर्णश्चा प्रत्ययः इति सूत्रेण अकारः अष्टादशानां संज्ञकः इकारः अष्टादशानां संज्ञकः उकारः अष्टादशानां संज्ञकः ऋकारः त्रिंशत् भेदानां संज्ञकः एवं तथा नृकारः तत्र ओ इति द्वादशानां संज्ञकौ भवतः ऐ औ इति इत्यपि द्वादशानां संज्ञकौ भवतः। एवं रूपेण तत्र विचारः भवति। अत्र भाष्यकारः कथयति एतेन सर्वेण समुदितेन वाक्येन अन्यत्र सवर्णानां ग्रहणं भवति। अर्थात् हलन्त्यम् आदिरन्तेन अयुण् इत्यादि सूत्रेषु हलन्त्यम् आदिरन्तेन सहेता तुल्यास्य प्रयत्नं सवर्णं नाझ्झलौ अणुदि सवर्णश्चा प्रत्ययः एते तत्र भवन्ति। तत्र हलन्त्यम् आदिरन्तेन सहेता नाझ्झलौ अथ च तत्र तुल्यास्य प्रयत्नं सवर्णम् अणुदि सवर्णश्चा प्रत्ययः एतानि पञ्चसूत्राणि भवन्ति। एतेषु पञ्चसूत्रेषु मध्ये एतद् ज्ञानं नास्ति यत् अकारः अष्टादशानां संज्ञा इकारः अष्टादशानां संज्ञा उकारः अष्टादशानां संज्ञा ऋकारः नृकारः तत्र त्रिंशत् भेदानां संज्ञकः एकारः एकारः ओकारश्च एतौ तत्र द्वादशानां संज्ञकौ एवं ऐकारः औकारः अपि
एतौ अपि द्वादशानां संज्ञकः यावालः तत्र द्वयोदेव संज्ञकः एतस्य ज्ञानं तत्र न भवति अपितु अन्यत्र अत्रैव लिखितम् अन्यत्र सवर्णानां ग्रहणं भवति अतः न च अत्र इकारः शकारं गृह्णाति अतः इकारः शकारस्य ग्रहणं कर्तुं न शक्नोति एतस्मिन् विषये प्रसङ्गः भवति तत्र कुत्र स्यात् तत्र एतेभ्यः त्रिभ्यः यथा अस्य चौ इति सूत्रे तो अस्य चौ इति सूत्रे यः अकारः सः अष्टादानां संज्ञकः भवति यतोहि तस्मात् भिन्नः भवति न तु अणित् इत्यादि सूत्रेषु एवं तत्रापि तत्र शङ्का भवति यत् अन्यत्र विषये कथम् एतस्य ग्रहणं स्यात् यथा अत्र विश्वपा इत्यत्रापि ढत्वापत्तिः स्यात् तत्र आकारस्य प्रश्लेषः आकारसहितः अच आच् आच् हल् च अज्झलौ न आज्झलौ इति नाज्झलौ एवं रूपेण तत्र विचारः भवति एवमेव तत्र हे यासो हे पिपासो इत्यादि विषयेपि तत्र षत्ववारणाय प्लुताकारस्य प्रश्लेषः तेन आश्च आश्च इति औ आभ्यां तत्र आभ्यां सहितः अच आच् आच्च हल् च आज्झलौ न आज्झलौ इति नाज्झलौ एवं रूपेण तत्र समासः क्रियते अत्र पूर्वं तत्र दीर्घः आकारः अनन्तरं प्लुत आकारः पूर्वं यदि प्लुत आकारः स्यात् तर्हि प्रगृह्याच नित्यम् इति सूत्रेण तत्र प्रकृतिभावः स्यात् अतः पूर्वं दीर्घाकारः आश्च आश्च इति औ आभ्यं सहितः अच आच् आच्च हल् च इति आज्झलौ न आज्झलौ इति नाज्झलौ एवं रूपेण तत्र सूत्रस्य स्वरूपं भवति अत्रापि काचन शङ्का जायते यत् न इति यदा अत्र न सूत्रेण समासः स्यात् तेन अत्र नकारस्य लोपे सति नुडागमे सति अत्र अनाज्झलौ इति रूपं स्यात् न तु नाज्झलौ इति रूपं स्यात् इत्यपि केचन वदन्ति तत्र अत्र निषेधवाचकः न इति तत्र अव्ययः भवति अव्ययपदं वर्तते स्तनेतेन सह अत्र समासः अतः अत्र लोपः न भवति केचन अत्र न इत्यत्र प्रकृतिभावं स्वीकुर्वन्ति तत्रापि नकारस्य लोपे अभावे नाज्झलौ इति रूपं सिद्ध्यति एवं रूपेण तथा व्याख्यानं जातं वर्तते अत्र अनया रीत्या अतएव अन्यत्र इकारः शकारं गृह्णाति तेन कुमारी शेते इत्यत्र शकारे परे अत्र दीर्घस्य आपत्तिर्भवति तद्वारणाय तत्र अकासवर्णे दीर्घ इति सूत्रे अचि ग्रहणं सार्थकं भवति इत्यपि प्रतिपादितमस्ति एवं रीत्या तत्र विचारः वर्तते चेत् विवृतम् ऊष्मणाम् ईषत्यनुवर्तते इति भाष्य व्याख्यानं सिद्धान्त व्याख्यानं स्यात् तर्हि वाक्यापरिसमाप्तेर्वा इति कथनस्य किमपि तात्पर्यं न सिद्ध्यति अनेन ज्ञायते एतत् सूत्रं प्रत्याख्यातं न भवति इति भाष्यरीत्यैव तत्र समाधानं जायते अपि च अत्रैव भाष्यकारः तत्र अग्रे तत्र आक्षेपं विदधाति यथैव तर्हि इकारः शकारं न गृह्णाति एवं इकारमपि न गृह्णीयात् अर्थात् यथा तत्र इकारः शकारं न गृह्णाति एवं यथा तत्र इकारस्य सवर्णः शकारः न भवति तो दीर्घादयः इकारः ये सन्ति तेपि सवर्णाः न भविष्यन्ति तेषामपि ग्रहणं न स्यात् तत्र को दोषः स्यात् कुमारी ईहते कुमारीहते अत्र अकाः सवर्णः दीर्घः इति सूत्रेण अत्र दीर्घः न स्यात् तदा उच्यते नैष दोषः यदेतत् अकाः सवर्णे दीर्घः इति प्रत्याहार ग्रहणं करोति तत्र इकारः ईकारं गृह्णाति शकारं न गृह्णाति तत्र यतोहि अत्र अकाः सवर्णे दीर्घ इत्यत्र प्रत्याहार ग्रहणं वर्तते तो प्रत्याहार ग्रहणस्य किं तात्पर्यं प्रत्याहार ग्रहणे तत्र नियमः भवति प्रत्याहारस्य तद्वाच्यवाच्ये निरूढा लक्षणा स्वीक्रियते तेन अत्र अक्वाच्यवाच्यत्वं दीर्घाकारे दीर्घ ईकारे वर्तते तस्य ग्रहणात् अत्र भविष्यति किन्तु शकारस्य न भवति कथं नाज्झलो इति सूत्रेण निषेधः अपराः अज्झलोः प्रतिषेधे शकार प्रतिषेधः
अज्झल्त्वात् तत्र अज्झलोः प्रतिषेधे शकारस्य प्रतिषेधः भविष्यति। कथम अज्झल्त्वात्? अज्झलोः प्रतिषेध सकार शकारेण सवर्ण संज्ञा प्रतिषेधः प्राप्नोति। किं कारणम्? अज्झल्त्वात् यत् अच्छैवि शकारः हल् च कथम तावत् अस्त्वम् इकारः सवर्ण ग्रहणे शकारं गृह्णीयात् एवं अस्त्वम् हल्षु च उपदेशः सिद्धम्। तत्र को दोषः? तत्र सवर्ण लोपे दोषः। तत्र सवर्ण लोपे दोषः भवति। परश्यतानि कार्याणि जरो जसरि इति लोपः न प्राप्नोति। अर्थात पूर्वः यः विचारः सञ्जातः तस्यैव अत्र आवृत्तिः क्रियते। अत्रैव भाष्यकारः वार्तिकं स्मरति सिद्धम् अनस्त्वात्। सिद्धमेतत् कथम् अनस्त्वात्? कथम् अनस्त्वम्? अधुना कथम् अनस्त्वम् इत्यस्य विषये पुनः तन्न स्मारयति यत् विवृतम् ऊष्मणां तत्र ईषत् अनुवर्तते तेन ऊष्मणां तत्र ईषत् विवृतं प्रयत्नं वर्तते तथा अस्त्वं वर्तते। अपितु भाष्यकारः केवलं तदेव वार्तिकं स्थापयति वाक्यापरिसमाप्तिर्वा। अर्थात उक्ता वाक्यापरिसमाप्तिः तेनैव अत्र अनस्त्वं सिद्ध्यति। इत्थं भाष्यकारः प्रतिपादयति। अस्मिन् पक्षे वा इत्येतत् असमर्थितं भवति। अर्थात वा इत्यस्य तत्र उल्लेखः न कार्यः। कथम? यतो हि विकल्पः नास्ति। अत्र वैकल्पिके स्थितौ एव तत्र वा इत्यस्य कथनं भवति। कथं वैकल्पिकत्वं नास्ति? यतो हि अत्र हेतुभेदः नास्ति, साध्यभेदः वर्तते। कथम? तत्र सिद्धि विषये अनस्त्वं हेतु, अनस्त्व विषये वाक्यापरिसमाप्ति हेतु। अत्र कैयटः तथा व्याख्यात्यपि एकत्र ही साध्ये हेतु विकल्पः भवति। हेतु साध्य भेदः। सिद्धेः अनस्त्वं हेतु, अनस्त्वस्य वाक्यापरिसमाप्ति हेतु। नागेश भट्ट अत्र केवल तुल्यार्थानां विकल्पः न्यायात् इत्यर्थः एवं रूपेण व्याख्यातवान्। अर्थात नागेश भट्टः अपि अत्र मौनः भवति। तत्र तद्भाष्यं यद् वर्तते यत् स्पृष्टम स्पर्शानामकरणम ईशत् स्पृष्टम अंतस्थानां विवृतम स्वराणाम ईशत् इत्यनुवर्तते स्वराणां च विवृतम ईशत् इति निवृत्तम एवं रूपेण यद् व्याख्यानं सिद्धम् अनस्त्वात् इति वार्तिकस्य वर्तते तस्मिन् विषये भाष्यकारः अत्र मौनः तिष्ठति, न किमपि ब्रवीत्। अनेन ज्ञायते यत् एतस्य सूत्रस्य प्रत्याख्यानं नागेश सम्मतम् अपि नास्ति, कैयट सम्मतम् अपि नास्ति। अन्यथा अत्रापि तस्य भाष्यस्य उल्लेखः एताभ्यां करणीयः स्यात्। अतएव अग्रे भाष्यकारः कथयति एतच्च समर्थितम्। अर्थात वाक्यापरिसमाप्तेर्वा अत्र यः हेतुः अत्र दत्तः वर्तते सः हेतुः एव अत्र समर्थितः वर्तते। कथम्? अस्तु वा शकारस्य सकारेण सवर्ण संज्ञा मा बाभूत्। अत्र सकारस्य सकारेण संज्ञा तत्र न भवतु नाम का हानि। ननु चोक्तं परश्यतानि कार्याणि झरो सवर्णि इत्यत्र लोपः न स्यात्, तो मा भूल्लोपः। अत्र लोपोऽपि मा भवेत्, न काचित् हानि। ननु च भेदः भवति। सति लोपे द्विषकारम्, अस्ति लोपे त्रिषकारम्। एवं रूपेण तत्र यदा लोपः भवति तदा द्विषकारं रूपं भवति, लोपे अभावे तत्र त्रिषकारं रूपं भवति। भाष्यकारः तत्र समाधानाति नास्ति भेदः। असत्यपि लोपे द्विषकारमेव। कथं? विभाषाद्विर्वचनम्। अर्थात तत्र द्वित्व विधानं विकल्पेन भवति अनच चेति सूत्रेण। लोपः यः वर्तते सः नित्यः भवति। तो एवमपि भेदः। असति लोपे कदाचित् द्विषकारं कदाचित् त्रिषकारं, सति लोपे द्विषकारमेव। तत्र उच्यते विभाषाद्विर्वचनेपि स कथं भेदो न। अर्थात भेदः कथं नास्ति? यदा नित्यः लोपः स्यात् तदा भेदः न भविष्यति। विभाषा तु स लोपः। अत्र उच्यते यथा भेदस्तथास्तु। अर्थात अत्र यह लोपः वर्तते सः नित्यः स्यात्। विभाषा तु स लोपः। यदि अत्र नित्यः लोपः स्यात् विभाषा स लोपः एवं तत्र व्यवहारः। भाष्यकारः समाधानं यथा अभेदस्तथास्तु।
अत्र लोपः कदा तत्र वैकल्पिकः सिद्ध्यति इति तावत् विचार्यते। लोपः तदैव वैकल्पिकः सिद्ध्यति यदा झरो झरि सवर्णे इति सूत्रे झयो होन्यतरस्याम् इत्यस्मात् सूत्रात् तत्र अन्यतरस्याम् इति ग्रहणस्य अनुवर्तनं भवति। चेत् अनुवर्तनं न स्यात् तर्हि तत्र वैकल्पिकः लोपः न स्यात्। एवं तत्र विचारः आगतः। अत्र विचार्यते यत् अन्यतरस्याम् इत्यस्य अनुवर्तनं तत्र भवति वा न वा भवति, अत्र विचार्यते। अत्र वस्तुतः अत्र तत्र अन्यतरस्याम् इत्यस्य ग्रहणं भवति। हलः परस्य झरो वा लोपः स्यात् सवर्णे झरि एवं रूपेण तत्र विचारः वर्तते। अत्र एतं वक्तुं शक्यते यत् अन्यतरस्याम् इत्यस्य ग्रहणं यत् अनुवर्तते अत्र व्यवस्थित विभाषा स्वीक्रियते। तो व्यवस्थित विभाषायाः अंगीकारात् तथा दोषः न भवितुमर्हति, अर्थात् तत्र लोपः नित्यः भवति। अतएव भाष्यकारः कथयति यथा अभेदस्तथा एतत् समाधानं। वस्तुतः समाधानं तदेव वर्तते यत् तयोः अत्र सवर्णसंज्ञा नैव भवति। सवर्णसंज्ञायाः अभावात् तत्र तयोः ग्रहणमेव न स्यात्। फलतः अत्र न कश्चन दोषः। एवं रूपेण समाधानम् अत्र विहितं तथा विचारः विवर्तते। अनया रीत्या तत्र ज्ञायते यत् नाझलो इति सूत्रं सार्थकं वर्तते परश्चतान् इत्यादि सिद्धये। अतः नाझलो इति सूत्रं व्यर्थं न भवति। ईषद् विवृतम् ऊष्मणं यत् कथनं तत्र शाकलं विहाय न अन्ये ये तत्र विचारकाः आचार्याः सन्ति ते न केऽपि स्वीकुर्वन्ति। अस्मात् हेतोः सः विचारः तत्र त्यज्यते, अर्थात् इदं सूत्रं तत्र प्रत्याख्यातं नैव स्वीकरणीयम् इति विचारेण ज्ञायते। एवं तत्र यतोहि यथा तत्र ये सन्ति अपि च एकः पक्षः अपरोऽपि वर्तते। सर्वे विवृताः विवृतत्वेन गृह्यन्ते, अन्यथा किं स्यात्? तत्र अकारस्य सवर्णः दीर्घः आकारः प्लुत आकारः न स्यात्। यतोहि अन्ये विद्वांसः तत्र दीर्घाकारस्य विवृततरं प्रयत्नं स्वीकुर्वन्ति, अपि च प्लुताकारस्य विवृत्तमं प्रयत्नं स्वीकुर्वन्ति। तेन ह्रस्वः आकारः तत्र प्रक्रियादशायां यद्यपि विवृतः भवति, किन्तु तत्र विवृततरः यः दीर्घः आकारः विवृत्तमः यः तत्र प्लुतः आकारः तेषां तत्र सवर्णत्वं कथं स्यात्? सवर्णत्वाभावे तत्र दीर्घादि कार्यं न स्यात्। अस्माद् हेतोः विवृतत्वेन सकलानां विवृतानां ग्रहणात् ईषिद् विवृतस्य विवृतत्वेन ग्रहणं स्यात्। तथापि तत्र आपत्ति भवितुमर्हति। सा आपत्तिः तदैव परिहृता स्यात् यदा नाझलो इति सूत्रं स्वीक्रियते। नाझलो इति सूत्रं स्वीक्रियते चेत् तत्र दोषः न भवति। फलतः तत्र विवृतत्व सर्वस्यापि ग्रहणात् तत्र विवृतत्वेन यदा गृह्यते तदा तत्र विवृतत्वेन सकलानां विवृतानां ग्रहणात् तत्र आकार हकारयोः इकार शकारयोः अत्रापि सवर्णापत्तिः स्यात्। तस्य समाधानं नाझलो इति सूत्र स्वीकारेण भवितुमर्हति इति तत्र विचारः अपरोऽपि भवितुमर्हति। एवं रूपेण नाझलो इति सूत्रस्य व्याख्यानं सम्पन्नं भवति। अनन्तरं सूत्रं वर्तते ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रस्य विचारः अस्माभिः क्रियते। एतत् सूत्रं प्रगृह्यसंज्ञा बोधकं वर्तते। अत्र विचारः भाष्यकारेण प्रस्तूयते। अत्र ईत् ऊत् एत् अत्र तपर्करणस्य का आवश्यकता? एतस्मिन् विषये प्रश्नः वर्तते। अत्र तपर्करणं किमर्थम् अस्ति? अत्र
उच्यते किमर्थम ईदादीनां तपराणां प्रगृह्य संज्ञा उच्यते। अतः तपरकरणात् केवलं दीर्घाणामेव ईकार ऊकार एकाराणां ग्रहणं स्यात्, प्लुतानां ग्रहणं न स्यात् इति मुख्यं प्रयोजनं वर्तते तपरकरणस्य। अतः भाष्यकारः समादधाति तपरस्तत्कालेसि इति तत्कालानां सवर्णानां ग्रहणं यथा स्यात्। तत्कालानां तत्र उच्चरितः यः शब्दः वर्तते तस्य यः कालः द्विमात्रिकः कालः, तद्द्विमात्रिकाः ये सन्ति ईकारः ऊकारः एकारः तेषामेव सवर्णानां ग्रहणं स्यात्, अन्येषां न स्यात्। तत्र केषां न स्यात्? उदात्तानुदात्तस्वरितानां, केषाम् उदात्तानुदात्तस्वरितानाम् एषे तेषां ग्रहणं स्यात्। तदा उच्यते अस्ति प्रयोजनमेतत्, तत्र किं तर्हि नहीं एवं तत्र केषां सवर्णानां ग्रहणं स्यात्, तत्र उदात्तानुदात्त स्वरितानाम्, अर्थात उदात्तः यः ईकारः उकारः एकारः, अनुदात्तः च यः ईकारः उकारः एकारः, स्वरिताश्च ये ईकारः उकारः एकारः एतेषां ग्रहणं स्यात्। उच्यते किं तपरकरणस्य प्रयोजनम् अस्ति वा? भाष्यकारः कथयति किं तर्हि, अर्थात अस्त्येव। किं प्रयोजनं वर्तते? प्लुतानां तु प्रगृह्य संज्ञा न प्राप्नोति। यदा अत्र तपरकरणं क्रियते प्लुतानां तत्र प्रगृह्य संज्ञा न भवति, केवलं दीर्घाणामेव भवति। कथम्? अतत्कालत्वात्। यतोहि तत्र ईत् ऊत् एत् इत्यत्र द्विमात्रिकाः एते गृह्यन्ते, अत्र तु त्रिमात्रिकाः ये सन्ति तेषां ग्रहणं न स्यात्, यतोहि ते तत्कालाः न सन्ति, न तु प्लुताः तत्कालाः वर्तन्ते। तदा उच्यते तेऽपि तत्कालः भवितुमर्हन्ति। कथम्? असिद्धः प्लुतः, तस्य असिद्धत्वात् तत्कालाः एव भवन्ति। यतोहि प्लुत विधायकानि यानि सूत्राणि सन्ति ते तत्र ये सन्ति तेषां पाठः कुत्र वर्तते, कथम् असिद्धत्वम् अस्ति, एतस्यापि विवेचनम् आवश्यकं वर्तते। तत्र प्लुत विधायकं यत् सूत्रं पूर्वं भवति तत् सूत्रमस्ति, तत्र किं नाम, तत्र पूर्वं दूराद्धूते च, अनन्तरं हैहे प्रयोग हैहयोः, एतानि सर्वाणि सूत्राणि यानि सन्ति तानि अष्टमाध्यायस्य द्वितीयपादे पठितानि सन्ति। फलतः तानि सूत्राणि अत्र प्रगृह्य संज्ञा विषये तत्र असिद्धानि भवन्ति। पूर्वत्र सिद्धं तत्र सपादसपाध्यायं त्रिपाद्य सिद्धाः इत्ययं रीतिः वर्तते। तत्र एतेषां तत्र सिद्धिः स्वयमेव स्यात्, प्रवृत्तिरेव न स्यात्। तदा तत्र तपरकरणस्यापि प्रयोजनं नास्ति, यथा तपरकरणम् अत्र न करणीयम् अनेन प्रतीयते। तत्र भाष्यकारः कथयति एवं न सिद्धः प्लुतः स्वरसन्धिषु, अत्र स्वरसिन्धुविषये एताः तत्र यत् प्लुत विधानं वर्तते तत् सिद्धं भवति। कथं? तत्र एकं सूत्रं वर्तते प्लुत प्रगृह्या अचिनित्यम्। प्लुत प्रगृह्या अचिनित्यम् इति सूत्रं यद् वर्तते तत् सूत्रं षष्ठाध्यायस्य वर्तते। यदा स्वरसन्धि विषये प्लुताः सिद्धाः भवन्ति तर्हि कुत्रापि प्लुतात् अचि परे प्रकृतिभाव विधानं संभवमेव न स्यात्, अथ च दीर्घादिकार्यमपि न स्यात्। अतः भाष्यकारः कथयति सिद्धः प्लुतः स्वरसन्धिषु। कथं ज्ञायते सिद्धः प्लुतः स्वरसन्धिषु इति एवं रूपेण तत्र व्याख्यानं क्रियते। यदयं प्लुतः प्रकृत्या इति प्लुतस्य प्रकृतिभावं शास्ति। कथं कृत्वा ज्ञापकं? सतो हि कार्येणः कार्येण भवितव्यम्। यदा कार्ये सिद्धः भवति तदैव कार्यं भवति। यदा अत्र प्लुतः एव न स्यात्, प्लुत प्रज्ञाच नित्यं इति सूत्रेण प्रकृतिभावः कथं स्यात्? अनेन ज्ञायते यत् स्वरसन्धि विषये प्लुतः सिद्धः भवति। यदा इत्थमपि तत्र
ज्ञापयितुं शक्यते। यत् प्लुत प्रज्ञा तत्र प्रकृति विधानं परित्यज्य अन्यत्र स्वरसन्धि विषये प्लुतः असिद्धः भवति इत्थं न ज्ञापयितुम् तत्र शक्यते। कथं? तत्र ज्ञापकानि सामान्यापेक्षकानि भवन्ति सामान्येन। तत्र सामान्यापेक्ष ज्ञापकं भवति, विशेषापेक्ष ज्ञापकम् अत्र न भवति। अस्मात् हेतोः अत्र सामान्यापेक्ष ज्ञापकं भवति, सिद्धः प्लुतः स्वरसन्धिषु एवं रूपेण। प्रश्नः भवति अत्र किमेतस्य ज्ञापने प्रयोजनं? किमर्थम् एतस्य ज्ञापनं क्रियते? का आवश्यकता ज्ञापनस्य वर्तते? प्रकृतिभाव विषये एव तत्र ज्ञापकत्वं स्यात्, तदा उच्यते अतोरोरप्लुतादप्लुते इत्येतत् न वक्तव्यं भवति। अर्थात् अप्लुतात् अप्लुते, अतोरोरप्लुतादप्लुते इति सूत्रे तत्र अप्लुतात् इति वर्तते पूर्वम्, अनन्तरम् अप्लुते इति वर्तते। तो अप्लुतादप्लुते एतस्य आवश्यकता तत्र न भवति, एतस्य ग्रहणस्य तत्र आवश्यकता तत् विनापि कार्यं स्यात्। उच्यते पुनः अपि किमतो यत् सिद्धः प्लुतः स्वरसन्धिषु संज्ञा विधौ असिद्धः तस्य असिद्धः तत्काल एव भवन्ति। तत्र प्रश्नः भवति, भवतु न स्वरसन्धि विषये प्लुतः सिद्धः भवति, नायं विषयः तत्र स्वरसन्धेः, अयं विषयस्तु वर्तते संज्ञायाः। तो संज्ञा विषये सः सिद्धः भवतु। यदा सिद्धः भविष्यति तदा सः तत्र दीर्घः एव स्यात्। अतः अत्र संज्ञा विधानं प्रकृति संज्ञा तत्र प्रक्रिया संज्ञा विधानं स्यादेव, तत्प्रकरणस्य न काचिन आवश्यकता वर्तते। एवं रूपेण तत्र भाष्यकारः भवति किमतो यः सिद्धः प्लुतः स्वरसन्धिषु संज्ञा विधौ असिद्धः तस्य असिद्धत्वात् तत्कालाः एव भवन्ति, फलतः तत्प्रकरणस्य न किमपि प्रयोजनम् आयाति अनया रीत्या प्रतीयते। भाष्यकारः कथयति एवं न संज्ञा विधौ च सिद्धः, संज्ञा विधि विषयेपि सिद्धः भवति। कथं सिद्धः भवति? यतो हि तत्र यद् ज्ञापनं वर्तते तत्र केवलं एतदेव वर्तते सिद्धः प्लुतः स्वरसन्धिषु। एवं नास्ति सिद्धः प्लुतः संज्ञा विधि स्वरसन्धि विधिषु। इत्थं चेत् ज्ञापनं स्यात् तर्हि मन्यते, किन्तु एतादृशं व्याख्यानं नास्ति, एतादृशं ज्ञापनं नास्ति, तर्हि कथं सिद्धः भवति संज्ञा विधौ? उच्यते कथं? कार्यकालं हि संज्ञा परिभाषम्, यत्र कार्यं तत्रोपस्थितं द्रष्टव्यं, प्रगृह्या प्रकृत्या इत्युपस्थितं भवति, एतद्विवचनं प्रगृह्यम्। अर्थात् तत्र कार्यमित्थमस्ति, तो हि संज्ञानां किं प्रयोजनं वर्तते? व्यावृत्तिर्व्यवहारो वा संज्ञायाः प्रयोजनम्। तत्रापि व्यवहारः मुख्यं प्रयोजनं वर्तते संज्ञानां। चेत् व्यवहारः न भवेत् तर्हि संज्ञाकरणमेव अनर्थकं स्यात्। प्रगृह्य संज्ञा किमर्थं वर्तते? प्रगृह्या संज्ञा वर्तते प्लुत प्रक्रिया अचनित्यम् इति सूत्रेण प्रकृतिभाव विधानार्थम्। तर्हि यानि तत्र प्रगृह्य संज्ञा विधायकानि सूत्राणि सन्ति तानि सर्वाणि कार्यकालपक्षे उपस्थितानि भवन्ति प्लुत प्रगृह्य अचनित्यम् इति सूत्र व्याख्यान समये, अर्थात् तस्य सूत्रस्य वाक्यार्थबोध समये। तात्पर्यं किमस्ति? यदा कार्यं तदा संज्ञा एवं रूपेण कार्यकालपक्षस्य सम्बन्धः भवति। अत्र प्रगृह्य संज्ञा विधायकानि प्लुत विधायकानि सर्वाणि शास्त्राणां तत्र बुद्धिर्भवति। तत्र शास्त्राणि न गच्छन्ति, शास्त्राणां तत्र बुद्धिर्गच्छति। तो बुद्धिः तत्र गन्तुमर्हति, यतो हि शास्त्राणि यत्र उपदिष्टानि तत्रैव भवन्ति। अतएव तत्र नागेशभट्टेन एतस्मिन् विषये परिभाष्येन्दुशेखरे तत्र कार्यकालं संज्ञा परिभाषम् इति व्याख्यावसरे तत्र बुद्धिरेव तत्र उपतिष्ठते, तत्र तानि सूत्राणि गच्छन्ति, यतो हि सूत्राणि तत्र तु यत्र उपदिष्टानि, अतएव तेषां तत्र मुख्यतया तत्र तेषां तत्र सत्ता द्विधा स्वीक्रियते।
एकदा यत्र उपदिष्टानि तानि सूत्राणि सन्ति सा सत्ता तेषां भवति एकत्र येषां यत्र बुद्धिर्भवति तो कार्यकालपक्षे एतेषां तत्र बुद्धिर्भवति शास्त्राणां तो शास्त्राणां बुद्धौ सत्यां तेषां तदा उपस्थितिः मन्यते यतो हि कार्यविधानमेव शास्त्राणां प्रयोजयित्वा तत्र यस्मिन् समये प्लुत प्रगृह्याच नित्यम् इति सूत्रस्य वाक्यार्थबोधः भवति तस्मिन् समये तत्र एतानि सर्वाणि प्रगृह्य संज्ञा विधायकानि सूत्राणि बोधकानि सूत्राणि तत्र उपतिष्ठन्ति अथ उपतिष्ठन्ते एवमेव तत्र एतदपि एतान्यपि प्लुत विधायकानि सूत्राणि अपि उपस्थितानि भवन्ति अस्मात् हेतोः तत्र तेषाम् असिद्धिर्नैव जायते एवं रूपेण तत्र कथ्यते कार्यकालमी संज्ञा परिभाषं यत्र कार्यं तत्र उपस्थितं द्रष्टव्यं प्रगृह्याः प्रकृत्याः इति उपस्थितम् इदम् ईदुदे द्विवचनं प्रगृह्य अत्र पुनः अपि तत्र प्रश्नः भवति किं पुनः प्लुतस्य प्रगृह्य संज्ञा वचने प्रयोजनं भवतु न भवतः कथनम् अस्माभिः स्वीक्रियते यत् संज्ञा विषयेपि तत्र असिद्धिः न भवति प्लुतानां प्रगृह्य संज्ञा भवतु न तर्हि किं प्रयोजनं सिद्धं भवेत् प्लुत विधानेन अथवा प्लुत विधानं न भवति चेत् तर्हि कस्य असिद्धिः स्यात् इत्यपि तत्र शङ्कते उच्यते प्रगृह्याश्च प्रकृतिभावो यथा स्यात् यतो हि यदा प्रगृह्य संज्ञा भविष्यति तदा प्रगृह्य संज्ञा तत्र प्रकृतिभावः स्यात् अत्र प्रायः सर्वे विचारयन्ति प्रगृह्य तत्र प्रकृतिभाव विधानमेव अस्माकं प्रयोजनम् तत्र प्लुत विधानेन भवतु नाम प्रगृह्य संज्ञा विधानेन वा भवतु यदा प्लुत विधाने नैव तत्र प्रकृतिभावः भवति प्लुत प्रगृह्याच नित्यं प्लुत प्रगृह्याच नित्यम् इति सूत्रेण तर्हि तत्र एतेषां तत्र प्रगृह्य संज्ञा विधानस्य का आवश्यकता इति प्रश्नः भवति अतः भाष्यकारः कथयति मा भूदेवं प्लुतः प्रकृत्या इत्येवं भविष्यति भाष्यकारः कथयति एवं नास्ति नैवं शक्यम् उपस्थिते हि दोषस्य तत्र उपस्थिते दोष उपस्थिते नाम तत्र इति शब्दे परे अत्र दोषः उपस्थितः इत्यत्र अत्र इति शब्दः तत्र भवति इति कारणेन यत्र इति शब्दस्य प्रयोगः भवति इति शब्दस्य अर्थः भवति उपस्थित इति उपस्थिते हि दोषः इति शब्दे परे दोषस्य कुत्र एवं वर्तते अप्लुतवद् उपस्थिते इत्यत्र पठिष्यति हि आचार्यः वद् तत्र वद् वचनं प्लुत कार्य प्रतिषेधार्थम् अत्र वद् वचनं यद् वर्तते तत् प्लुत कार्य प्रतिषेधार्थं वर्तते प्लुत प्रतिषेधे हि प्रगृह्य प्लुत प्रतिषेध प्रसंगो अन्येन विहितत्वात् क्योंकि प्लुत प्रतिषेधे ही प्रगृह्य प्लुत प्रतिषेध प्रसंगः अन्येन विहितत्वात् अत्र प्लुत प्रगृह्य प्लुत प्रतिषेध प्रसंगः अन्येन तत्र विहितत्वात् एवं रूपेण समाधानं कृतं वर्तते तदुच्यते तस्मात् प्लुतस्य प्रगृह्य संज्ञा एषितव्या तदर्थम् अत्र प्लुतस्य प्रगृह्य संज्ञा अत्र करणीया यतो हि तत्र कार्यं वर्तते प्लुत प्रतिषेधे हि प्रगृह्य प्लुत प्रतिषेध प्रसंगः अन्येन विहितत्वात् एवं तत्र वाक्यमस्ति तो तस्य वाक्यस्य संरक्षणं कदा स्यात् यदा प्लुतस्यापि प्रगृह्य संज्ञा स्यात् तदर्थम् अत्र प्लुतस्य प्रगृह्य संज्ञा अत्र आवश्यकी वर्तते तो प्रगृह्याश्रयः प्रकृतिभावः यथा स्यात् तदर्थम् अत्र प्लुतस्यापि प्रगृह्य संज्ञा विधानम् आवश्यकम् अत्र पुनः अपि विचारः भवति यदि पुनः दीर्घाणाम् अतपराणां प्रगृह्य संज्ञा उच्यते एवमपि एकारः एकः सवर्णान् गृह्णीयात् ईकारो कारौ न गृह्णीयात् अर्थात यदा पुनः दीर्घाणाम् अतपराणां प्रगृह्य संज्ञा उच्यते
तत्र किं स्यात्? दीर्घाणाम् अतपराणाम् अर्थात तपरकरणं न क्रियते, प्रगृह्य संज्ञा सामान्य उच्यते, किं स्यात्? तो एवमपि एकारः एक एव, यतोहि एकारः तु एकः एव वर्तते, तो एकः सवर्णान् गृह्णीयात्, ईकारौ कारौ न गृह्णीयात्। ईकारौ कारौ कथं न गृह्णीयात्? एकारः कथं गृह्णीयात्? यतोहि एकारस्य तत्र उपदेशः वर्तते, ए ओङ् इत्यत्र, अण्त्वेन एकारस्य ग्रहणं भवति। तो अविधीयमानः अण् एकारः, तस्य सवर्णाः भवन्ति, तत्र उदात्तादयः द्वादश वर्तन्ते, तेषां संज्ञा भवति एकारः, तेन सवर्णानां ग्रहणं स्यात्। किन्तु यः दीर्घः इकारः, यः दीर्घः ऊकारः वर्तते, तयोः अण्त्वेन ग्रहणमेव न स्यात्, यतोहि तेषाम् उपदेशः नास्ति। तत्र एकमात्रिकानाम् अ इ उण् इत्यत्र एकमात्रिकानाम् अकार इकार उकाराणां तत्र ग्रहणं वर्तते, तर्हि तेषां तत्र ग्रहणं कथं स्यात्? तत्रापि तपरकरणस्य आवश्यकता नास्ति। किं कारणम्? अनर्थत्वात्, अर्थात् अण्त्वेन एतेषां ग्रहणं न भवति। अत्रोच्यते, भाष्यकारः अत्र विचारयति सम्यक्, यदि पुनः ह्रस्वानाम् अतपराणां प्रगृह्य संज्ञा उच्यते, ह्रस्वाणां तत्र स्यात्, तदा सर्वेषां ग्रहणं स्यात्, दीर्घादीनामपि स्यात्, प्लुतानामपि स्यात्, सर्वेषां ग्रहणं स्यात्। उच्यते नैवं शक्यम्, अतएव न भवति, यतोहि अन्यत्र अनर्थः स्यात्। कुत्र अनर्थः स्यात्? इहापि प्रसज्येत अकुर्वन् हि अत्र, अकुर्वन् ह्यत्र, तो अकुर्वन् हि अत्र, अकुर्वहि अत्र, अकुर्वन् अकुर्वहि अत्र, अकुर्वहि अकुर्महि, अकर्वम् अकुर्वहि अकुर्महि एवं रूपेण रूपं भवति। तत्र अकुर्वहि अत्र इत्यत्रापि हि इत्यस्य, तो हि अकुर्वहि इति यः इकारः सः द्विवचने वर्तते। उत्तम पुरुष तत्र क्री धातोः तत्र लङ्लकारे द्विवचने, उत्तम पुरुष द्विवचने तत्र अकुर्वहि इति रूपं वर्तते। अत्र इकारः द्विवचनान्तः वर्तते, ह्रस्वः वर्तते, अस्यापि प्रगृह्य संज्ञा स्यात्, यतोहि अत्र ह्रस्वकारस्य ग्रहणं, ह्रस्व इकारस्य ग्रहणं वर्तते। फलतः अत्र अकुर्वहि अत्र एवं रूपेण प्रयोगः स्यात्, अकुर्वहि ह्यत्र इति प्रयोगः न स्यात्। अतः दीर्घाणां ग्रहणं करणीयम्। तस्मात् दीर्घाणामेव तपराणां प्रगृह्य संज्ञा वक्तव्या। दीर्घाणां च उच्यमाना प्लुतानां न प्राप्नोति, दीर्घाणां उच्यमाना प्लुतानां न भवति। प्लुतानां प्रगृह्य संज्ञा वारणाय अत्र तपरकरणम् आवश्यकं वर्तते, रूपेण तत्र समाधानं जायते। एवं तर्हि किं न एतेन यत्नेन यसिद्धः प्लुतः स्वरसन्धिषु असिद्धः प्लुतः तस्य असिद्धत्वात् तत्काला एव भवन्ति। कथं? यत्तद् ज्ञापकत्वं प्रकृति नित्यं प्लुतभावी प्रकृत्या इत्येवं विज्ञायते, प्लुतभावी प्रकृत्या इत्येवमेतद् विज्ञायते। यतोहि अयं विचारः तत्र भिन्नः वर्तते, तस्य विचारस्य तत्र पूर्णतया विचारणाय समयः अपेक्षते, समयस्तु सञ्जातः, तस्मात् हेतोः अत्र विरम्यते। श्वः वयम् एतस्मिन् विषये चर्चां कर्ताः स्मः। भवतु नाम सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।